अथ श्री सांब सदाशिव भुजंग प्रयात स्तोत्रम्। श्री गुरुभ्यो नमः। हरि ओम। कदा वा विरक्ति कदा वा सुभक्ति कदा वा महायोगी संसेव्य मुक्ति हृदाकाशमध्ये सदा संवसन्तम् सदानन्दरूपं शिवं साम्बुमीढे। कदा वा विरक्तिः कदा वा सुभक्तिः कदा वा महायोगी संसेव्यमुक्तिः हृदाकाशमध्ये सदा संवसन्तं सदानन्दरूपं शिवं साम्बुमीढे। सुधीराय हंसै सुपुण्यावधस्मै सुरश्री समेतै सदाचारपूतै सदोषै सुरुद्राक्षभूषाविशेषै दिनैर्विभूत्यङ्गराजोज्ज्वलाङ्गै शिवध्यानसंसक्त शुद्धान्तरङ्गै महाशैव पंचाक्षरी मंत्रशुद्धैः तमोमोचकैरेचकै पूरकाद्यैः समुद्वीपताधार महाब्जषटकैः हठल्लाम्बिकाराय योगप्रभावां कुण्टकुण्डली व्यक्तमहावकाशाः सहस्रारपद्मस्थितां पारवारां सुधामाधुर्यं साधुरित्याप्यबद्धिः सदानन्दकैन्दर्यमहायोगिवृन्दैः सदा सेव्यमानं समुज्जम्भमानं महापुण्यपाके पुनः पुण्डरीके सदा संवसन्तं चिदानन्दरूपम्। तटित्पूज्यजटाजूटवाटी नटज्वंहुकन्या तुटीन्या समेत महान् अर्घ्यमाणिक्यकोटिवहीरः प्रभापूरितान्देन्दुशेखावसंसम् फणाभ्रोन्मणानि कुण्डलालोलकर्णाः द्वयी चारुता दर्पणान् दण्डभागं सुनेत्रालिकं सादरभूविलासं समन्दास्मितास्यारविन्दश्रयत्वम् लसत्पीवरां सद्वयं नीलकण्ठं महोरस्थलं सूक्ष्ममध्यप्रदेशं वलिद्योतमानोदरं दिव्यनाभिं कुठारैनशाम्बनचिन्ताभ्यां कराभ्यां मुखाब्जैस्तुवन्तं कराब्जोर्नमन्तं विधिं मानयन्तं निर्लालयन्तम् गणान् पोषयन्तं मधुर्मुक्तिवन्तं गुहं चैकदन्तं करेण स्पृशन्तं महादेवमन्तर्भजेऽहं भजेऽहं सदा पार्वतीशं भजेऽहं सदानन्दरूपं भजेऽहं चिदानन्दरूपं भजेऽहं भुजङ्गप्रयातस्तवं साम्बमूर्ते इमं ध्यानगम्यं तदेकाग्रचित्तं पठेद्यः सुभक्तं समर्थकृतार्थं सदा तस्य साक्षात् प्रसन्नः शिवः स्यात् सदा तस्य साक्षात् प्रसन्नः शिवः स्यात् सदा तस्य साक्षात् प्रसन्नः शिवः स्यात्। इति श्रीमद्शङ्करभगवत्पादाचार्यविरचितं श्री सांब सदाशिव
भुजङ्गप्रयातस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु।